ॐ श्री शिवसहस्रनामस्तोत्रं पठेत्। वासुदेव उवाच ततः स प्रयोद्भुक्ता मम तातो युधिष्ठिर प्राञ्जलिः प्रायः विप्रश्रेण निःसङ्ग्रहमादितः। उपमनुवाच ब्रह्म प्रोक्तैः प्रियोक्ते वेदवेदाङ्गसम्भवः सर्वलोकेषु विख्यातं स्तुतं स्तोस्यामि नामाभिः। ब्रह्मादिविहितः सत्यं सिद्धः सर्वस्वसाधिके ऋषीणां तान्निना भक्ताया कृत्य वेद कृतात्मना। यथोक्तेः साधुभिः ख्याते मुनिभिस्तप्तशिवैः प्रवरं प्रथमं सर्गं सर्वभूतहितं शुभम्। श्रुतेः सर्वत्र जगर्ति ब्रह्मलोकवतारितः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्ते सनातनम्। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेणं भवदेवं भक्तस्तं परमेश्वरम्। तेन ते श्राविष्यामि यत् तद्ब्रह्म सनातनं न शक्तं विस्तरात् कृत्स्नं वक्तुं सर्वश केनचित्। युक्तेनापि विभूतीनामपि वर्षशतैरपि यशादिर्मध्यमन्तं च सुरैरपि न गम्यन्ते। कस्तस्य शक्नुयाद् वक्तुं गुणान् कारयन् माधव कितु देवस्य महतः सङ्कीर्तितार्थपदाक्षरम्। शक्तितक्षरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्तौ तु तत्त्वोऽनुज्ञानं शक्तः स्तोतुमीश्वरम्। तेन भनुज्ञान्तः स्तुतो येषस्तदा मया अनादिनिधनस्याहं जगद्धोनेर्महात्मनः। नाम्नां कञ्चितस्य मुददेशं वक्ष्याभ्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः। शृणु नाम्ना चयं कृष्ण यदुक्तं पदयोनिना दशनाम सहस्राणि या यानः प्रकीर्तिताः। तानि निर्मस्य मनसा दध्नो द्रुतमिवाद्भुतं गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथेत्यतसारमुदधृतम्। सर्वपापापहमिदं चतुर्वेद समन्वितम्। प्रयतेनाधिगतयं धार्य च प्रयतात्मना मङ्गलं पौष्टिकं चैव रक्षोधनं पावनं महत्। इदं भक्तदाय दातव्यं श्रद्दधानास्तिकाय च न श्रद्दधानरूपाय नास्तिकायाजितात्मने। यज्ञाध्वर्युश्च देवं कारणात्मानमीश्वरम् स कृष्ण नरकं याति सह। देवेभ्यः सहात्मजः। इन्द्रं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्। यं ज्ञात्वा अपि गच्छेत् परमां गतिं पवित्रं मङ्गलं मेधं कल्याणमिदमुत्तमम्। इदं ब्रह्मपुरा कृत्या सर्वलोकपितामहः सर्वस्तवानां राजते दिव्यानां समकल्पयत। तदा प्रभूति चेद्वायमीश्वरस्य महात्मनः स्वराज इति यातो जगत्मरपूजितः। ब्रह्मलोकदयं सर्गे स्तवराजो अवतारितः यतो स्तण्डिहः पुरा प्राप्तेन तण्डीकृतोऽभ्यभक्तः। सर्गोच्यद्वात भूलोकं ताण्डिनावतारस्तिय सर्वमङ्गलमाङ्गलं सर्वपापप्रणाशनम्। निगदिष्यसे महाबाहो स्तवानामुत्तमं स्तवं ब्रह्मणामपि यत् ब्रह्म पराणामपि यत् परम् तेजसामपि यत् तेजस्तपसामपि यत् ततः शान्तानामपि यः शान्तो धृतीनामपि या धृतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवः ऋषीणामपि यस्पृशिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभक्ता प्रभक्तामपि योगिनामपि यो योगी कारणानां च कारणं यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामिततेजसः अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु। यच्युक्तमनुजवान् कामान् अवाप्स्यसि इति हि शिवसहस्रं नामस्तोत्रं सम्पूर्णम्। नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।